श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनं मे वशमानय स्वाहा। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्ये ॐ नमः शिवाय। ॐ ॐ ॐ श्रीगुरुभ्यो नमः। मगलचर्लवेणुगोपाल दत्तात्रेय नमः। ॐ राम दत्तात्रेय नमः। ओम श्री गुरुभ्यो नमः। सप्तर्षि स्मरणम्। कश्यपोऽत्रिर्भरद्वाजो विश्वामित्रो अथ गौतमः यमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृता। ओम सप्त ऋषिभ्यो नमः। कश्यपोऽत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः यमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृता। कश्यपोऽत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः यमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृताः। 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 कश्यपोऽत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः यमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृता। ओम सप्त ऋषिभ्यो नमः। कश्यप अत्रि भरद्वाज विश्वामित्र गौतमः यमदग्नि वसिष्ठः सप्तैते ऋषयः स्मृता। कश्यपो अत्रि भरद्वाजो विश्वामित्रोऽथ गौतमः यमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृता। कश्यपोऽत्रि भरद्वाजो विश्वामित्रो अथ गौतमः यमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृता। कश्यपोऽत्रि भरद्वाजो विश्वामित्रो गौतमः यमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृताः। ओम सप्त ऋषिभ्यो नमः। कश्यपोऽत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः यमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृता। ओम सप्त ऋषिभ्यो नमः। अथ सप्त चिरञ्जीविस्तोत्रम्। ओम अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः। सप्तैतान् संस्मरेन् नित्यं मार्कण्डेयमथाष्टमं जीवेद्वर्षशतं प्राज्ञः अपमृत्युविवर्जितः। अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः। अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः। अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः।
अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः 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 सप्तैतान् संस्मरे नित्यं मार्कण्डेयमधास्तमम् जीवेद्वर्षशतं प्राज्ञः अपमृत्युविवर्जितः अश्वत्थामा बली व्यासो हनुमा विभीषणः कृपः परशुरामा सप्तैते चिरजीविनः अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः सप्तैतं संस्मरेन् नित्यं मार्कण्डेय अधाष्टमं जीवेद्वर्षशतं प्राज्ञः अपमृत्युविवर्जितः अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः सप्तैतान् संस्मरेन् नित्यं मार्कण्डेयमदाश्रमं जीवेद्वर्षशतं प्राज्ञः अपमृत्युविवर्जितः शुभं भूयात् लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु। ओम शान्तिः शान्तिः शान्तिः। स्वस्ति।